ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः. श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित्. अदच्वत्वं प्रसुतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः. अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमस्य तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा. अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन्नता निर्वर्तन्ति भूयः. तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसुता पुराणी. निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा. द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञे गच्छन्तमूढा पदमव्यव्यं तत्. न तद्भासयते सूर्यो न शशाङ्को न पावकः. यद्गत्वा निवर्तन्ते तद्धाम परमं मम. ममेवांशो जीवलोके जीवभूता सनातन. मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति. शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरा. गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च. अधिष्ठाय मनश्चायं विषयानुपसेवते. उत्क्रामन्तं स्थितं वापि भुजान्वा गुणान्वितं. विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा. यतन्तो योगिनश्चैन पश्यन्त्यात्मव्यवस्थितं. यतन्तो कृतात्मानो नैनं पश्यन्त चेतसः. यदाधिगतं तेजो जगद्भासयतेऽखिलं. यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्विमामकम्. गामाविश्य च भूतानि धारयाम्यहमोजसा. पुष्यामि चौषधी सर्वा सोमो भूत्वा रसात्मकः. अहं वैश्वानरो भूत्वा प्राणिनां न देहमाश्रितः. प्राणापानसमायुक्तः पञ्चाम्यन्य चतुर्विधं. सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृति ज्ञानपपोहं च. वेदैश्च सर्वेऽहं देवैद्यो वेदान्तकृद्विदेव चाहं. द्वाविमो पुरुषो लोके क्षर चाक्षर एव च. क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते. उत्तमपुरुषस्तन्यः परमात्मेत्युतरुतः. यो लोकत्रयमाविश्य बिभर्त्यव्य ईश्वरः. यस्मात्क्षरमितोऽहं अक्षरादपि चोत्तमः. अतोऽस्मि लोके वेदे च प्रतिता पुरुषोत्तमः. यो मामेव समूढो जानाति पुरुषोत्तमं स सर्वविभजति मां सर्वभावेन भारत. इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ. इतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत. ओम तत्सत्. श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः. श्रीकृष्णार्पणमस्तु.